गणेशपुराणं क्रीडाखण्ड चतुश्चत्वारिंशोऽध्यायः। दिवोदासकथा। कीर्तिरुवाच। ढुण्डिराजावतारोऽयं ख्यातस्ते शक्तिसम्भवः दुरासदवधार्थाय त्रिलोकीपालनाय च। एकपादस्थितस्तुण्डनगरे चैकपादतः स्थितो दैत्यं समाक्रान्त्य वाराणस्यामिति श्रुतम्। उभाभ्यामपि पादाभ्याम् उभयत्र स्थितिः कथम्। एवं मे संशयं ब्रह्मन् उदत्वं सर्वविद्यतः। मुनिरुवाच। किमसाध्यं विश्वरूपे विश्वकर्तरि विश्वपे विश्वव्यापिनि विश्वेशे ढुण्डिराजे च शासति। विश्वान्तर्यामिनि परे विश्वसंहारकारिणि सप्तपातालचरणे स्वर्गव्यापि शिरोरुहे। सर्वतः पाणिचरणे सर्वतः श्रोत्रचक्षुषी मनसश्च श्रुतीनां च ब्रह्मादीनां च योगिनाम्। अगम्ये गत्वतो वायु पृथिवी जलरूपिणी यस्य रोमाञ्चरन्ध्रेषु ब्रह्माण्डानां ये कोटयः। भ्रमन्ते पवनोद्भूताः पतंगा इव व्योमनि। संशयो वा वितर्को वा तस्मिन्मातर्न विद्यते। अनेकरूपिणि विभो प्रभुः कर्तुं चराचरम्। यदेच्छया भवेद्राज्ञी सुधा विषस्वरूपिणी। अमृतं विषरूपं च तत्र किं किं न संभवेत्। अवतारस्य देवस्य विचित्र गतिरुच्यते। कियन्त ह्यवतारा वै कदा कुत्रेति निश्चितम्। न शक्यते सुरैः सर्वैः स शेषैरपि सर्वदा। अतस्त्यक्त्वा तु सन्देहं कथां शृणु मयेरिताम्। यां श्रुत्वा सर्वधर्मज्ञे मुच्यते पापसञ्चयात्। सूर्यवंशोद्भवो राजा दिवोदासो भवत्पुरा। वदान्यश्च महामाणी मान्यो भूमण्डलेऽखिले। वक्ता बृहस्पतिसमः सर्वज्ञ सर्वदा शिवः। वेदशास्त्रपुराणानां ज्ञानी विज्ञजनप्रियः। कामिनी मोहनतनोर्जितेन्द्रियतया स्थितः। उपकारपरो नित्यं परद्रोहपराङ्मुखः। निःस्पृह परवित्तेषु स्थूललक्ष्ये पराक्रमी। तपसा तस्य तुष्टेन ब्रह्मणा राज्यमुत्तमम्। काश्यां वृष्टिविहीनायां दत्तं लोकोपकारिणां। सर्वदेव बहिष्कारात् सोऽपि जग्राह बुद्धिमान्।
स्वयमेवाभवत्सोत रविरिन्द्रो हुताशनः मरुच्चन्द्रश्च धर्मेण पालयामास तां पुरीं तपसा तस्य सञ्जाता वृष्टिर्लोकायितस्ततः अविमुक्तं समायाताः प्रशशंसनृपं च तम् तस्य पत्नी सुशीला सा नाम्ना नाम पतिव्रता धर्मशीला दानपरा पतिवाक्यपरायणा आचारं व्यवहारं वा प्रायश्चित्तमसौ नृपः पण्डितैः कारयामास राजदण्डं न चाददे शिवेन मरुतः सर्वे मन्दारगिरिमन्वयुः नापमृत्युर्नशोको वा नैव दुःखं हि कस्यचित् उत्पातास्त्रिविधानासंस्तस्मिन् राज्ये प्रशासति आहाकार शमं यातो नावृष्टिवेतो महान् पशुपक्षी मनुष्याणां सस्यानि च बहून्यपि यदा यत्तं प्राणिमात्रं जातानि वृष्टियोगतः स्वाहा स्वधावषट्काराः स्वाहा स्वधावषट्काराः सर्व आसन् यथा पुरा ते च देवा सुखं प्राप्ता ये प्रार्थयन् नृपं पुरा यं तुष्टुभूसुरा सर्वे ब्रह्मवाक्यप्रणोदिताः सोऽपि नानास्तुतिं चक्रे देवानां दर्शनाद्भृशम् सोऽपि नानास्तुतिं चक्रे देवानां दर्शनाद्भृशम् इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते चतुश्चत्वारिंशोऽध्यायः।